श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र युष्माकं पुरतः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। एतस्य श्लोकस्य पदविच्छेदं जानीमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अस्य श्लोकस्य अन्वयः एवं भवेत्। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्लोकक्रमेण एव वर्तते अन्वयः। इदानीं श्लोकस्य भावार्थं वयं किञ्चित् जानीमः। अत्र रामाय नमः इति विचारः अस्ति, रामाय प्रणामः इति विचारः अस्ति। यं वयं सर्वेपि रामः इति नाम्ना पूजयामः तस्य प्रार्थना अत्र अस्ति। तं रामं भिन्नाः भिन्नाः जनाः भिन्न भिन्न नामभिः आह्वयन्ति स्म, पूजयन्ति स्म इति अत्र सूचिता वर्तते। रामाय नमः। तं रामं रामस्य पिता दशरथः रामभद्रः इति कथयति स्म। रामभद्रः मङ्गलकरः इति पिता सहजतया आह्वयति स्म तं। रामचन्द्रः इति तस्य माता कौसल्या तम् आह्वयति स्म। रामचन्द्रः, रामः चन्द्रः इव वर्तते, तादृशः रामचन्द्रः, तस्मै नमः रामचन्द्राय। पुनश्च वेदाः अस्ति, सः पूज्यः अस्ति, देवः अस्ति, अतः वसिष्ठादयः महर्षयः तं वेदाः इति प्रार्थयन्ति स्म अथवा आह्वयन्ति स्म। तस्मै वेधसे नमः। रघुनाथः इति मन्त्रिणः, तस्य अयोध्याराज्यजनाः एव तम् आह्वयन्ति स्म। रघुनाथः इति रघुवंशस्य नाथः, नायकः, स्वामी अस्ति इति कारणतः रघुनाथः इति तस्य नाम आसीत्। पुनश्च सीता वदति स्म नाथः इति, तस्मै नाथाय रामाय नमः इति। पुनश्च सीतायाः पतये नमः। ये मिथिलानगरस्य जनाः सीतायाः परिवारसदस्याः ये आसन्, सीतायाः मातापितरौ पुनश्च तत्रत्याः जनाः रामम् एषः सीतायाः पतिः अस्ति इति तस्य परिचयं प्राप्नुवन्ति स्म। एवं प्राज्ञाः विशिष्टरूपेण अत्र कथां कथयन्ति। एकः एव रामः भिन्नभिन्नजनैः भिन्नभिन्ननामभिः आहूतः वर्तते, प्रार्थितः वर्तते इति अत्र बहु सुन्दरतया अस्मिन् श्लोके प्रदर्शितम् अस्ति। एनं श्लोकम् एकवारम् अनुष्टुप् छन्दसि गायाम। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। एनं सुन्दरं श्लोकं कण्ठपाठं कुर्वन्तु, अभ्यासं कुर्वन्तु, अर्थं जानन्तु। शुभमस्तु। धन्यवादः।